हरि ओम् नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः प्रथमभागस्य दशमं दिनम्। अग्रिमयोः द्वयोः श्लोकयोः सः पुनः वदति किमर्थं सः रथः मध्ये स्थापनीयः इति सः अर्जुनः वदति। तत्र 22तमः श्लोकः। यावदेतान्निरीक्षेऽहं योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे। अत्र पदच्छेदः यावत् एतान् निरीक्षे अहं योद्धुकामान् अवस्थितान् कैः मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे। पुनः यावदेतान् तत्र पुनः जष्ट्वसन्धिः भवति। निरीक्षे अहं तत्रापि पुनः एजन्तसन्धिः भवति। पुनः कैः मया तत्र पुनः विसर्गस्य रेफादेशः। पुनः अत्र अन्वयं पश्यामश्चेत् अत्र निरीक्षे इत्येतत् तत्र क्रियापदम्। अत्र निरीक्षे नाम पश्यामि इति अर्थः। निरीक्षणं करोमि पश्यामि इत्येव अर्थः। तत्र निरीक्षे इत्येतत् उत्तमपुरुष एकवचनरूपम्। अतः तत्र कर्ता अहम् इति भवति। अहं निरीक्षे इति। पुनः कान् अथवा किं निरीक्षे इत्यत्र पुनः अवस्थितान् एतान् योद्धुकामान् अहं निरीक्षे। अत्र अवस्थितान् अत्र वर्तमानान्, पुनः एतान् इमान्, पुनः योद्धुकामान् योद्धुम् इच्छन्तः ये सन्ति तान् इति योद्धुकामान् अहं निरीक्षे इति अर्थः। पुनः कुत्र इति चेत् अस्मिन् रणसमुद्यमे। अत्र अस्मिन् रणसमुद्यमे तत्र रणस्य समुद्यमः इति षष्ठीतत्पुरुषः। अत्र रण द्विधा अर्थः भवति। समुद्यमे इत्यत्र युद्धे इत्यपि अर्थः भवति, तथा अत्र युद्धप्रयत्ने इत्यपि अर्थः भवति। रण उद्यमे इत्यपि अर्थः भवति तत्र। रणसमुद्यमे अवस्थितान् एतान् योद्धुकामान् अहं निरीक्षे इति एकं वाक्यम्। तद् पुनः किमर्थं सः योद्धुकामान् द्रष्टुम् इच्छति इति चेत् तत्र पुनः एतद् उच्यते कैः मया सह योद्धव्यम् अस्ति इति ज्ञातुम् अहम् अवस्थितान् एतान् योद्धुकामान् अहं निरीक्षे. So to know with whom I have to fight, I want to see the people who are desired to fight. So तथा अर्थः भवति कुत्र रणसमुद्यमे युद्धक्षेत्रे अथवा युद्धे. इदानीम् अत्र पूर्वतनश्लोके उक्तं सेनयोः उभयोः मध्ये रथं स्थापय इति. इदानीम् अस्मिन् श्लोके सः रथः सेनयोः उभयोः मध्ये कुत्र स्थापनीयः इति सः वदति. कथम्? अत्र यावत् शब्देन उच्यते यावत् पर्यन्तं गत्वा रथं स्थाप्यते चेत् तत्र अहम् एतान् सर्वान् सम्यक् द्रष्टुं शक्नोमि इति तत्र अर्थः गम्यते. So wherever the ratha is placed, from there I can see all योद्धुकामान् from that position. So तथा रथं स्थापय इति उच्यते, वदति सः. So वस्तुतः सेनयोः उभयोः मध्ये रथं स्थापय इति वदति, परन्तु कुत्र स्थापनीयः रथः उभयोः मध्ये इति चेत् यत्र यस्मिन् स्थाने अथवा यतः अहं सर्वान् द्रष्टुं शक्नोमि तत्र मम रथं स्थापय इति तत्र पूर्णार्थः. वस्तुतः एतद् अर्जुनः किमर्थम् इति न वदति, एतद् कुत्र रथः स्थापनीयः तन्निमित्तम् एतद् वाक्यं सः वदति इति ज्ञेयम्. ओके, अवगतम् इति मन्ये. सो अतः यावति स्थाने स्थित्वा अहम् अस्मिन् रणसमुद्यमे कैः मया सह योद्धव्यम् इति ज्ञातुम् अवस्थितान् एतान् योद्धुकामान् निरीक्षे तत्र मम रथः अथवा मम रथं स्थापयतु इति
सम्पूर्णवाक्यं भवति। 23तमः श्लोकः। योत्स्यमानानवेक्षेऽहं यायेतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः। अत्र पदच्छेदः। योत्स्यमाना अवेक्षे अहं या एते अत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीर्षवः। अस्तु, इदानीम् अवेक्ष्य अहं तत्र पुनः पूर्वरूपसन्धिः। अत्र एते इत्यत्र या एते इति भवति। पुनः तत्र अयादेशे कृते यकारलोपः विकल्पेन भूत्वा तत्र या एते इति रूपं। पुनः एते अत्र पुनः तत्रापि पूर्वरूपसन्धिः भवति। पुनः समागताः धार्तराष्ट्रस्य दुर्बुद्धेः युद्धे, तत्र दुर्बुद्धेर्युद्धे पुनः तत्र रेफादेशः भवति। अनन्तरं प्रियचिकीर्षवः। अस्तु, अत्र अन्वयं पश्यामश्चेत् अत्र अवेक्षे इति तत्र क्रियापदम्, अत्र निरीक्षे इति पूर्वतनश्लोके आसीत्, तथा अत्र अवेक्षे इति तस्यापि अर्थः अहं पश्यामि इत्येव अर्थः। अहं योत्स्यमानान् अवेक्षे। अत्र योत्स्यमानान् इत्यत्र युद्ध धातोः लृट् लकारस्य पुनः तत्र शानच् प्रत्ययः क्रियते, ततः योत्स्यमानशब्दः सिद्ध्यति। सो दोस् हू आर् गोयिङ्ग् टु फैट्, सो तथा अर्थः। सो अहं योत्स्यमानान् अवेक्षे। पुनः तत्र ते के इति चेत् तत्र ये एते अत्र समागताः, दोस् हू हेव् असेम्बल्ड् हियर्, तान् योत्स्यमानान् अहम् अवेक्षे। पुनः ते कीदृशाः सन्ति इति चेत् अत्र दुर्बुद्धेः धार्तराष्ट्रस्य प्रियचिकीर्षवः सन्ति ते युद्धे। सो ते युद्धे दुर्बुद्धेः धार्तराष्ट्रस्य प्रियचिकीर्षवः सन्ति, ते अत्र समागताः सन्ति, अहं तान् योत्स्यमानान् अवेक्षे। अत्र पुनः दुर्बुद्धेः धार्तराष्ट्रस्य पुनः दुर्बुद्धिः, तत्र पुनः दुष्टा बुद्धिः अथवा दुर्गता बुद्धिः इति तत्र बहुव्रीहि समासः। सो दुर्बुद्धेः इति पुनः षष्टि रूपं धार्तराष्ट्रस्य विशेषणं भवति। सो यस्य बुद्धिः दुर्गता अस्ति सः दुर्बुद्धिः इति उच्यते। अत्र धार्तराष्ट्रस्य पुनः धार्तराष्ट्रः नाम दुर्योधनः, धृतराष्ट्रस्य अपत्यं पुमान् इति धार्तराष्ट्रः। सः दुर्योधनः धार्तराष्ट्रः दुर्बुद्धिः अस्ति इति तत्र गम्यते। तस्य दुर्योधनस्य प्रियचिकीर्षवः युद्धे अत्र समागताः सन्ति। अत्र प्रियचिकीर्षवः इत्यत्र प्रियं चिकीर्षन्ति इति प्रियचिकीर्षवः द्वितीया तत्पुरुषसमासः भवति। प्रियं चिकीर्षन्ति इति प्रियचिकीर्षवः इति। पुनः चिकीर्षवः इत्येतत् पुनः चिकीर्षुः इति एकवचनरूपं, कर्तुम् इच्छुः इत्यस्मिन् अर्थे चिकीर्षुः इति रूपम्। तस्मात् पुनः बहुवचने चिकीर्षवः, प्रियं चिकीर्षवः, प्रियं कर्तुम् इच्छवः, इच्छन्ति, प्रियं कर्तुम् इच्छन्ति इति अर्थः। पुनः अत्र प्रियम् इत्यनेन तस्य अन्वयः वस्तुतः धार्तराष्ट्रस्य भवति। सो युद्धे धार्तराष्ट्रस्य प्रियं कर्तुम् इच्छन्ति ये सन्ति, ये अत्र समागताः, तान् योत्स्यमानान् अहं पश्यामि इति सः अर्जुनः वदति। अत्र पुनः प्रियं नाम अत्र धृतराष्ट्रस्य दुर्योधनस्य एव प्रियम् इति उच्यते। अत्र प्रियं नाम अत्र दुर्योधनः यदिच्छति तत् कर्तुं सिद्धाः सन्ति इति अर्थः। तत्र तद् उत्तमकार्यं वा अनुत्तमकार्यं वा तद् भिन्नं, परन्तु तत्र दुर्योधनेन यद् इष्यते तत् कर्तुं, तत् प्रियतमं कार्यं कर्तुम् एते सिद्धाः सन्ति। तत्र धर्मः वा अधर्मः वा किमपि भवतु, तत् तेन प्रीतं कार्यं कर्तुं सः इच्छति, ते इच्छन्ति इति तत्र भावः। पुनः कीदृशः दुर्योधनः अस्ति? दुर्बुद्धिः अस्ति सः दुर्योधनः।
तस्य बुद्धिः दुष्टा अस्ति इति तत्र भावः। पुनः धार्तराष्ट्रस्य इति पदप्रयोगेन किं ज्ञायते? दुर्योधनस्य इति ज्ञायते, तथा सः भावः दुर्बुद्धिता तत्र धृतराष्ट्रे अपि काचित् वर्तते इति ज्ञापनार्थं तत्र धार्तराष्ट्रप्रयोगः इति केचन वदन्ति अतः। अस्तु, अतः पूर्णार्थं पश्यामः चेत् दुर्बुद्धेः धार्तराष्ट्रस्य प्रियचिकीर्षवः ये अत्र समागताः सन्ति तान् योत्स्यमानानहम् अवेक्षे इति सम्पूर्णार्थः भवति। सरलः एव अर्थः। अत्र पुनः दुर्बुद्धिः इति किमर्थम् उच्यते इति चेत् वस्तुतः तस्मिन् पक्षे ये सन्ति ते सर्वे अपि अर्जुनस्य बान्धवाः एव सन्ति। पुनः तत्र एतदपि उक्तमस्ति, तेषाम् अस्माभिः सह पूर्ववैराभावे कथं प्रतियोगित्वं प्रकल्प्यते तत्राह धार्तराष्ट्रस्य इति. So, as everyone on the other side, they're all the relatives are known people of Arjuna, and there is no Shatrutvam earlier between Arjuna and them. But why this has happened? Because of Dhartarashtra, and the Visheshanam of Dhartarashtra is Durbuddhi. So because of Durbuddhi of Dhritarashtra, here Durbuddhi is Tatpurusha, Durbuddhi of Duryodhana, so they all become the Shatrus of Arjuna. So that's the bhava expressed here. So there are three shlokas here. First one, he asks him to place the ratham in the middle. Second shloka where he says where to place the ratham. And third, he says why he wants to place the ratham there in the middle. So tatha kramaha bhavati tatra. Thank you all for watching this video online. If you have anything to ask or share, you can post them on the comment section below. If you like to join this live course, you can use the link given in the description for registration, and make sure that you meet the prerequisites of the course. And if you like this course, please like and share this course with others. And dhanyavadaha, vayam punaha milishyamah.